ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वति नमस्तभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृताम् मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। गीताजी फॉलोड बाय रेणुका। अथ अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। रेणुका जी। ध्यानम् ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षीं घृतपाशाङ्कुशबाणचापहस्ताम् धृत नाट धृत अणिमादि धृ धृत ओके। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव रहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। श्लोका नंबर 51। तस्याह तस्य भगुधा शक्तिशूलादिभिर्भुवि तस्याह तस्य भगुधा शक्तिशूलादिभिर्भुवि तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि तस्य हतस्य बहुधा शक्तिशूलादिभिर्भुवि तस्य हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तो गस्तेनासञ्छतशोऽसुराः पपातयो वै रक्तो गस्तेनासञ्छतशसो सञ्छतसो तेन सञ्छतशोऽसुराः पपातयो वै रक्तौघस्तेना सञ्छतशोऽसुराः पपातयो वै रक्तौघस्तेना सञ्छतशोऽसुराः पपातयो वै रक्तौघस्तेन सञ्छतशोऽसुराः पपातयो वै रक्तौघस्तेन सञ्छतशोऽसुराः तस्याह तस्य भगुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तोघस्तेन सञ्छतशतोऽसुराः
तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौगस्तेनासञ्छतशोऽसुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौगस्तेनासञ्छतशोऽसुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तोगस्तेन सञ्छत शोऽसुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तोगस्तेन सञ्छत शोऽसुराः You can do Arvind. Yeah. तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेनासञ्छतशो सुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेनासञ्छतशो सुराः. So the fight is between the goddess and the Saktabija. So Shakti Shula Dibihi by Shakti Shula, etc. Baguda Hahatasya, wounded in many ways. Tasya Ahatasya, Baguda Ahatasya Tasya, Bhuvi, when his body fell, Bhuvi, on the earth, Raktoga, Raktogaha, Papata. Papata is fell. Rakta Oga, the stream of blood, Oga. Samoga, the Oga is stream, Rakta Oga. Well, then by that, Tena, Shatashaha, Asuraha, Shatashaha, the Sandhi, Cha, it has become Cha, Shatashaha in hundreds. That Asuraha, Asan means they came out in born, Asan, Sanjataha, Shatashaha, Asuraha, Sanjataha from the drops, from the blood drops which fell on the earth. From that, many asuras are born. Then the next shloka. Taischa sambhutairasurai sakalam jagat. Taischa sambhutairasurai sakalam jagat. तैश्चासुरासृक्सम्भूतैरसुरैर्सकलं जगत् तैश्चासुरासृक्सम्भूतैरसुरैर्सकलं जगत् तैषासुरासृक्सम्भूतैरसुरैः सकलं जगत् तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासी ततो देवा भयमा जग्मुरुत्तमम् व्याप्तमासी ततो देवा भयमा जग्मुरुत्तमम् व्याप्तमासीततो देवा भयमाजग्मुरुत्तमम् व्याप्तमासीततो देवा भयमाजग्मुरुत्तमम् व्याप्तमासीत् ततो देवा भयमाजगमुरुत्तमम् जग्मुरुत्तमम् व्याप्तमासीत् ततो देवा जग्मुरुत्तमम् व्याप्तमासीत्ततो देवा भयमाजग्मुरुत्तमम् व्याप्तमासीत्ततो देवा भयमाजग्मुरुत्तमम्
दैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयभाजग्मुरुत्तमम् तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमम् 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 असुरासृक्सम्भूतैः तैः असुरैः sakalam jagat vyaptam asid. The entire jagat was filled with those asuras who were born from that blood drops. Seeing that devaha bhayam ajjagmuhu uttamam, they got uttamam extremely frightened. They got fried. Devaha ajjagmuhu, they got frightened. Bhayam ajjagmuhu. Then the next shloka. तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा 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 उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु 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 तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच काली चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा
उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् दुःखितान् सुरान्. Seeing the devas who were sad, Chandika Varena Saha Sattva. So she told immediately, Kali, He Chamunde Vistirna Vadaram Kuru, may you open your mouth. She told Kali. Then the next Machchastrapata Sambhuta Rakta Bindun Mahasuran. Machchastrapata Sambhuta Rakta Bindun Mahasuran. मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् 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 रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना. रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना. रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान्. रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना. मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना Machshastra mama shastra. By my shastra, Machhastrapatasambhutan, this Mahasuran, Raktabindoho Raktabindun, Tvam Vaktrena, Anena Vaktrena, Vegina Praticha. This Asura, this Raktabindu, who is Machhastrapata, who is hit by my Shastra, my weapons, and Raktabindun, the blood drops which flows from his body. So that Tvam, you, Vaktrena, by your tongue, mouth, Vaktrena, Vegina, immediately you, Pratichatvam, you take Pratichatvam.
इति चण्डिका कालीं वदति. She tells Kali. Then भक्षयन्ती चररणे तदुत्पन्नान् महासुरान्. भक्षयन्ती चररणे तदुत्पन्नान् महासुरान्. भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् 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 एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति. एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति. एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति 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 भक्षयन्ति चररणे तदुत्पन्नान् महासुरान्. एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति. भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति तदुत्पन्नान् महासुरान् उत्पन्नान् महासुरान् Dakshyanti is not Kriya, but it's a participle. Swallowing. The Asuras Utpannan Asuran, Asuras who were born from the blood drops, Rane. Then you walk about in this Rana in the battlefield, swallowing them. Bhakshayanti. Bhakshayanti Chara. Asmin Rane in this battlefield. Chara. Tena Kim Bhavati. Daityaha Kshayam. Daityanam Yavam Yeshaha Kshayam. This Asura, and they will also become Kshinarattaha, devoid of blood. And they will die. Ksham Gamishyati, they will die. Daityaha, the Kshinarattaha, son, Shayam Gamishyati. Therefore, they also will perish, get destroyed. Then, Bhakshyamanas chogra nachotpatsyati chapare. Bhakshyamanas chogra nachotpatsyati chapare. भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे भक्ष्यमाणास्त्वया चोग्रा
न चोत्पत्स्यन्ति चापरे भक्ष्यमाणास्त्वया चोग्रा न चो न चो न चोत्पत्स्यन्ति चापरे भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे यत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् इत्युक्त्वा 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 तां ततो देवी शूलेनाभिजघानतम् भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् त्वया भक्ष्यमाणाः एते उग्राः असुराः. So when you swallow these asuras, apare na utpatsyanti, others will not be born. So when these asuras are killed, other asuras will not be born. So because blood drops were swallowed by Devi, sucked by Devi, then iti ukta Devi, then shulena tam ishi abhijakana, he pierced the asura with the shula, hit him with the shula. Then मुख्येन काली जगृहे रक्तबीजस्य शोणितम् मुखेन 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 काली जगृहे रक्तबीजस्य शोणितम् ततो सावजघानाथ गदया तत्र चण्डिकाम् ततो सावजघानाथ गदया तत्र चण्डिकाम् ततो सा वा जगानाथ गदया तत्र चण्डिकाम् ततो सा वा जगानाथ गदया तत्र चण्डिकाम् ततो सा वा
नाथ गदया तत्र चण्डिकां ततो सा वाजघानाथ गदया तत्र चण्डिकाम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा जघानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजगानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजगानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् Not मुखे jagrihe. One more kakara duplication doesn't happen. Jagrihe. Mukhena kali jagrihe. Jagrihe. But जगृहे not ओके jagrihe. Jagrihe. yes yes. मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् Jagrihe is lit lakara. Dhatu. Mukhena jagrihe. She took by the mouth. Raktabijasya. Raktabijasya. Raktam. Shonitam. Raktam. That Kali, she took the blood, swallowed the blood of Raktabija via mouth. Then Tataha Aso Tata Sava Jaghanata Pandi and Tataha Aso Ajaghanata Ajaghana Ata. Then she struck it the Raktabija with her Gada Chandika Atra Chandika. Then he struck he Saha Ajaghana Ata Gadaya. He struck the Chandika with the Gada. न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि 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 तस्या हतस्य देहातु बहुशुस्रावशोणितम् तस्या हतस्य देहातु बहुशुस्रावशोणितम् तस्या हतस्य देहातु बहुशुस्रावशोणितम् तस्या हतस्य देहातु बहुशुस्रावशोणितम् तस्या हतस्य देहात्तु बहुशुस्रावशोणितम् तस्या हतस्य देहात्तु बहुशुस्रावशोणितम् तस्याः तस्य देहात्तु बहुशुस्रावशोणितम् तस्याः तस्य देहात्तु बहुशुस्रावशोणितम्
न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात् बहुशुस्रावशोणितम् न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहातु बहुशुस्रावशोणितम् न न च चास्या sorry sorry ma Yeah, do it. sorry न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहातु बहुशुस्रावशोणितम् sorry ma न चास्या वेदनां चक्रे गदापातोल्पिकामपि तस्याः तस्य देहात्तु बहुशुस्रावशोणितम् न चास्या वेदनां चक्रे गदापातोल्पिकामपि तस्याः तस्य देहात्तु बहुशुस्रावशोणितम् न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात्तु बहुशुस्रावशोणितम् न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात्तु बहुशुस्रावशोणितम् गदापातः अपि अस्याः वेदानां न चक्रे किन्तु आहतस्य तस्य देहात् तु बहुशुस्रावशोणितम्. Even though she was hit by the gada, but it did not cause any pain for her. But from the body of the asura, Bhagususrava Shonitam, blood flowed. Bhagususrava, much blood flowed from the body of the asura. Yatastatastadraktreణ chamunda sampratichati. यतस्ततस्तद्भक्त्रेण चामुण्डा सम्प्रतीच्छति. यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति यतस्ततस्तत् यतस्ततस् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्य रक्तपातान्महासुराः. मुखे समुद्गता येऽस्य रक्तपातान् महासुराः. मुखे समुद्गता येऽस्य रक्तपातान् महासुराः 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 यतस्ततस्तद्भक्त्रेण चामुण्डा सम्प्रतीच्छति. मुखे समुद्गता येऽस्य रक्तपातान् महासुराः. यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्य रक्तपातान् महासुराः यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्य रक्तपातान् महासुराः यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छते मुखे समुद्गता येऽस्य रक्तपातान् महासुराः यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छते मुखे समुद्गता येऽस्य
रक्तपातान् महासुराः यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्य रक्तपातान् महासुराः यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्य रक्तपातान् महासुराः यतः ततः wherever Chamunda, that is Kali, tat vaktrena, by her mouth, sampratichati is swallow. Chamunda sampratichati tat vaktrenat tasyaha vaktrena, by her mouth. So wherever the blood drops were there, then that she swallowed. Then mukhe samudgata ye asuraha mukhe samudgataha. Those asuras who arose from the blood drops from her mouth, that also Raktapatat Mahasura, that also she swallowed. That comes in the next line, not complete. Asyaha ye asuraha Raktapatat Mahasuraha Samudgataha ye asyaha mukhe, from her mouth. That also she swallowed. That comes in the next line, next shloka. Tam Chakhadat Chamunda Papo Tasya Cha Shonitam. Tam Chakhadat Chamunda Papo Tasya Cha Shonitam. तांश्चक्खादाथ चामुण्डा पपौ तस्य च शोणितम् तांश्चक्खादाथ चामुण्डा पपौ तस्य च शोणितम् तां शखाधात चामुण्डा पपौ तस्य च शोणितं तां शखाधात चामुण्डा पपौ तस्य च शोणितम् तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः. देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः. देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः तांश्चखादात चामुण्डा पपौ तस्य च शोणितम्. देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः. तांश्चक्खादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः तांश्चक्खादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः तां शखाधात चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः तां शखादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः
ताम चखाद अथ ताम चखाद चामुंडा ताम चखाद she ate them not तान संधि चखाद चामुंडा तान असुरान चखाद पपौच तस्य शोणितम drank blood of them. Then Shulena by Shula by Vajrayuta thunderbolt Shula Trishula. Then Banehi Asibihi Rishtibihi arrows Asi is sword Tritiya. All these are weapons. Vajrena Shulena Banehi Asibihi Rishtibihi with a spears. Devi with all these weapons Jaghana she hit. That comes, the Kriya Padam comes in the next shloka. You have to bring it here. Jagana, Om Raktabija. Raktabijam Devi Jaghana. Jaghana Raktabijam Tam Chamundapi Tashonitam. Jaghana Raktabijam Tam Chamundapi Tashonitam. जगानरक्तबीजं तं चामुण्डापीतशोणितं जघानरक्तबीजं तं चामुण्डापीतशोणितं जघानरक्तबीजन्तं चामुण्डापीतशोणितं जघानरक्तबीजं तं चामुण्डापीतशोणितम् जघानरक्तबीजन्तं चामुण्डापीतशोणितं जघानरक्तबीजन्तं चामुण्डापीतशोणितम् सपपातमही पृष्ठे शस्त्रसङ्गसमाहतः सपपातमही पृष्ठे शस्त्रसङ्घसमाहतः सपपातमही पृष्ठे शस्त्रसङ्गसमाहतः सपपातमही पृष्ठे शस्त्रसङ्गसमाहतः सपपात महीपृष्ठे शस्त्रसङ्गसमाहतः सपपात महीपृष्ठे शस्त्रसङ्गसमाहतः सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः जघ्रानरक्तबीजं तं चामुण्डापीतशोणितम् सपपातमही पृष्ठे शस्त्रसङ्घसमाहतः जघानरक्तबीजं तं चामुण्डापीतशोणितं सपपातमही पृष्ठे शस्त्रसङ्गसमाहतः जघानरक्तबीजं तं चामुण्डापीतशोणितं सपपातमही पृष्ठे शस्त्रसङ्गसमाहतः जघानरक्तबीजन्तं चामुण्डापीतशोणितं सपपात महीपृष्ठे शस्त्रसङ्गसमाहतः जघानरक्तबीजन्तं चामुण्डापीतशोणितं सपपात महीपृष्ठे शस्त्रसङ्गसमाहतः जघानरक्तबीजन्तं चामुण्डापीतशोणितं सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः जघानरक्तबीजन्तं चामुण्डापीतशोणितं सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः चामुण्डया पीतशोणितं रक्तबीजं सः महीपृष्ठे पपात शस्त्रसङ्घातसमाहतः सन् पपात fell down on the महीपृष्ठ is महीपृष्ठे भूमौ papata patitavan he fell down. It is Asura who was struck by Shastra Sangaihi, by all the weapons. So he fell down, and the Asuras whose blood was drunk by Chamunda, he fell down on the earth. Then Niraktascha Mahipala Rakta Bijo Mahasuraha. Niraktascha Mahipala Rakta Bijo Mahasuraha. नीरक्तश्च महीपालरक्तबीजो महासुरः
नीरक्तश्च महीपालरक्तबीजो महासुरः नीरक्तश्च महीपालरक्तबीजो महासुरः नीरक्तश्च महीपालरक्तबीजो महासुरः नीरक्तश्च महीपालरक्तबीजो महासुरः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमभापुस्त्रिदशा नृप ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप ततस्ते हर्षमतुलम् अवापुस्त्रिदशा नृप ततस्ते हर्षमतुलम् अवापुस्त्रिदशा नृप ततस्ते हर्षमतुलमवापुस्त्रदिशा नृप ततस्ते त्रिदशा पुस्त्रिदन मवापुस्त्रिदशा नृप अवापुस्त्रिदशा नृप मवापुस्त्रिदशा नृप ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप ततस्ते हर्षमतुलम् अवापुस्त्रिदशा नृप नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्त्रिदशा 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 नृप नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप So, हे Mahipala, this Rishivacha to the Surata Nama Vaishyaha and the Raja. They were hearing the stories. So, therefore, Rishi addressing the Raja. Hey Mahipala, Niraktaha Saha Mahasuraha Raktabijaha Mahasuraha Tataha. Then he fell down on the ground. Papata Mahi Prishte Tataha. Then Te Harsham Atulam Avapuhu Tridashaha. Tridashaha, another name for Devaha. Devaha, Te Devaha. Harsham, Atulam Harsham. That is, Harsha is joy, which doesn't have Tula equal. So therefore they enjoy joys Atulam, not comparable, incomparable joy. Avapuhu they gained. Boundless joy. Boundless joy, yes. Boundless joy, limitless joy. Tridashaha, Avapuhu Bhagavachanam. Avapurvaka Abdatu Litlakara. Avapuhu. Hey Nripa, again Sambodhana. Hey Nripa, O king, addressing the Swarata, the merchant, and the king. Nishiruvacha. Then last line. Tesham matragano jato nanartha srangmadodhataha. Om. Tesham matragano jato nanartha srangmadodhataha. Om. तेषां मातृगणो जातो ननर्ता सृङ्मधोद्धतः ॐ तेषां मातृगणो जातो ननर्ता सृङ्मधोद्धतः ॐ तेषां मातृगणो जातो ननार्था Nanartha.
ननर्ता शृङ्मदोद्धतः तेषां मातृगणो जातो ननर्ता शृङ्मदोद्धतः ॐ तेषां मातृगणो जातो ननर्ता शृङ्मदोद्धतः तेषां मातृगणो जातो ननर्ता शृङ्मदोद्धतः ॐ This Matraganaha, the group of the Matra Devata goddesses, they also Tesha din Tesha Masuranam, Asrakis blood, Madhodataha, Hataha, they're not hit physically, they're mad. Asrakis by drinking the blood, they become intoxicated. Asrang Mada is intoxication. Madhodataha, Matraganaha, api Nanartha is dance from Nit Dhatu. Again, Nitlakara, remote past. Nanartha, Matraganaha, Nanartha. They dance intoxicated with drinking the blood of the Rakta Bija. So that is why Kali's tongue is sticking out. You will see in the picture. This is one reason. Drinking the blood of these Rakta Bija. This chapter is concluded. Iti Shri Markandeya Purane Savarnike Manvantare Devi Mahatmye Rakta Bija Vadho Nama Ashtamodhyayah. इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये रक्तबीजवधो नाम अष्टमोऽध्यायः. One time enough or two times? One time. Okay. इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये रक्तबीजवधो नामाष्टमोऽध्यायः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये रक्तबीजवधो नाम अष्टमोऽध्यायः Next is Nishimbhavada, Nishimbhavada. Then Devi Stuti, 11th chapter. The bigger chapter, I think. We'll stop here. We'll see what's class. Om Purnamadav Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti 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 Harihi Om Shri Guru Bhyo Namaha Harihi Om. We'll try to complete before Navaratri, if not before. So we can meet if you already 7:45 instead of 8 o'clock next week. Yes, Sharan. It's definitely Yeah, fine. Shanji, no problem. 7:45, so that's up to 9. Yeah. Dhanyavadaha. ಧನ್ಯವಾದ. Hare Krishna.